चतुर्थं भार्गतं शतकं हलमुखीस्तबकम् क्षीरवीचिपृषदसितं प्रेमधारिधरहसितं नाकराजनलिनदृशशोकहरे मम भवतु अध्वनो गलितचरणामध्वरक्षितिमविभवां मा दधातु पथि विमले वैभवे च हरितरुणी ब्रह्मणश्चितिरधनभः कायभागवगतिमती या तथा पृथगिव बभौ धर्मितां स्वयमपि गता मोदबोधविभवकृतप्राकृतेतरवरतनुः सर्वसद्गुणगणयुतं या ससर्जसुरमिथुनं पुंसि दीप्तवपुषितयोर्ब्रह्मशोकमिति लसति योषिते किल धियमधात्तस्य शक्तिरहमिति याभिमानबलवसतस्तामुदारतमविभवां मन्यते स्म वरवनितां स्वाधिदैवकतनुरिति आदिपुंसि गगनतनुर्यातनोति तनुजमतिं मा दधाति युवति तनुः प्राणनायक इति रतिं तां परां भुवनजननीं सर्वपापततिशमनीं तन्त्रजालविनुतबलां स्तौमि सर्वमतिममलाम् सा मतिर्विदितविषया सा रुचिर्विततविषया सा रतिर्विनुतविषया सा स्थितिर्विधुतविषया यत्र यत्र मम धिषणाग्राह्यवस्तु निगतिमती तत्र तत्र विलसतु सा सर्वगा सकलचरिता दुर्बलस्य बहुलबलैरर्धितस्य जगति कलैराधिदेवि तव चरणं पावनं भवति शरणम् पौरुषे भवति विफले त्वामयं जननि भजते किं नु ते यदि विमुखता पौरुषं कथय भजताम् कर्तुरप्रतहत गिरः पौरुषाच्छतगुणमिदं ध्यातुरस्खलितमनसः कार्यसिद्धिषु तव पदम् पौरुषं विदितमफलं काङ्क्षिते मम सुरनुते शक्तमीदृशितु समये श्रद्धधामि तव चरणम् पौरुषं यदि कविमतं देवि तेऽपि पदभजनं दैववादपटुवचसो मूकतैव मम शरणम् पूर्वजन्मसुकृतबलं दैवमम्ब निगदति यः भक्तिपौरुषविरहिणो भावितस्य रिपुदयितम् उद्यतस्य तव चरणं संश्रितस्य च सुरनुते पूर्वजन्मसुकृतबलश्रद्धयालमहृदयया अस्तु पूर्वभवसुकृतं मास्तु वा जननि जगतां साम्प्रतं तव पदयुगं संश्रितोऽस्म्यवविसृजवा नास्ति सम्प्रति किमपि किं भूतिमाप्स्यसि किमु ततः अन्यजन्मनि वितरणे का प्रसक्तिरमरनुते नान्यजन्मनि बहुशिवं नापि नाकभुवनसुखं कामये फलमभिमतं देहि सम्प्रति सचिनवा मेदिनी भुवनतलतो निस्तुलादुत गगनतः भास्करादुत रुचिनिदेः काम्यमीश्वरि वितर मे विष्टपे क्वचन वरदे दातुमीश्वरि कृतमतिं वारये जननि न परस्त्वां जनस्तव पतिमिव देहि वा भगवति न वा पाहि वा शशिमुखि न वा पावनं तव पदयुगं न त्यजामि हरिदयिते रक्षितुं भरतविषयं शक्तमिन्द्रहृदयसखी चन्द्रबिम्बरुचिरमुखी सा क्रियाद्भुवि गणपतिं सम्प्रहृष्यतु हलमुखीर्भास्वतीर्गणपतिमुनेः सा निशम्य सुरनृपतेर्मोहिनी सदयहृदया इति हलमुखीस्तबकम् भुजगस्य सुभृतास्तबकम् मरुदधिपमनो नादा मधुकरचिकुरास्माकं वृजिन विदुतिमा धत्तां विशदहसितलेशेन अखिलनिगमसिद्धान्तो बहुमुनिवरबुद्धान्तः सुरपरिभृतशुद्धान्तो भरतवसुमतीमव्याते भगवति भवती चेतो रतिकृतभवदिन्द्रस्य सतव जननि सन्तानद्रुमवनमतिरम्यं वा पतिरखिल युवश्रेष्ठः किमपि युवतिरत्नं त्वं वनविहृतिषु वाञ्छेतो हरणमभवदन्योन्यम्
मधुरललितगम्भीरैस्तव हृदयमुपन्यासैः वनविहरणलीलया महरदयि वो राजा कलवचनविलासेन प्रगुणमुखविकासेन भुवनपतिमनोहर्षि जननि वनविहारे त्वम् कनककमलकान्तास्याद्धवलकिरणवक्त्रेण असितजलजपत्राक्षीसितनलिनदलाक्षेण अलिचय निजधम्मिल्ला नवजलधरकेशेन मृदुलतमभुजावल्ली दृढतमभुजदण्डेन अमृतनिलयबिम्बोष्टि रुचिरधवलदन्तेन अतिमुकुरलसद्गण्डा विकुचजलजहस्तेन युवतिरतितरां रम्या सुललितवपुषायूना भगवति सचियुक्ता त्वं त्रिभुवनविभुनेन्द्रेण विकचकुसुममन्दारद्रुमवनवरवाटीषु विकरणमयि कुर्वाणा मनसि जमनुवृग्नासि तव सचिचिकुरे राजत्कुसुममरवृक्षस्य नवसलिलभृतो मध्ये स्फुरति वनवनक्षत्रम् अभजततरुरौदार्यं विभवमपि महान्तं सह विकचकुसुमसम्पत्या भगवति भजते यस्त्वाम् अमरनृपतिना साकं कुसुमितवनवाटीषु भगवति तव विश्रान्ते सजयति समयः कोऽपि अमरतरुवरच्छाया स्वयमुहुरुपविश्य त्वं सचिकृतिजनरक्षायै मनसि वितनुषे चर्चाम् किमु वसुवितराण्यस्मै सुमतिमुददधान्यस्मै क्षमत मम धनामुष्मिन् बलमुरुघटयानीति हरितरुणिकदा वामे विनमदवनचर्चासु स्मरणसमय आयास्यत्यमलहृदयरङ्गेते सचि भगवति साक्षात्ते चरणकमलदासोऽहं विहतु वसुमती लोके स्मर मम विषयं पूर्वम् नयति तव मनो दातुं स्वयमयि लघवे मह्यम् उपवनतरुकर्णे वा वदमदभिमतं कर्तुम् निजविषयमधिश्रेष्टा विपदि निपतितन्त्रातुं स्वकुलमपि सदध्यानं गमयितुमपधे श्रान्तम् अखिलभुवनसम्राजः प्रियतरुणि भवत्यैव मतिबलपरिपूर्णोऽयं गणपतिमुनिराधेयः न किमु भवति सन्देशे गतिवति कलुषे काले तव भजनमघं सद्यो हरिहयललने जेतुम् त्रिजगति सकलं यस्य प्रभवति पृथुले हस्ते सबकुलमहिमा कालो मम जननि विभूतिस्ते अनवरतगलद्भाष्पां भरतवसुमतीं त्रातुं वितरतु दयिता जिष्णोर्गणपतिमुनये शक्तिम् भुजगसि सुभृता एताः कविगणपतिना गीताः विदधतु मुदितां देवीं विबुधपतिमनोनाथाम् इति भुजगसि सुभृतास्तबकम् मणिमध्यास्तबकम् मंगलदायी पुण्यवतां मन्मददायी देवपते विष्टपराग्निहासलवो विक्रमदायी मे भवतु दृष्टिविशेषैः सीतवरैर्भूर्यनुकम्पैः पुण्यतमैः भारतभूमेस्तापततिं वासवकान्ता सा हरतु पावनदृष्टिर्योगिहिता भासुरदृष्टिर्देवहिता शीतलदृष्टिर्भक्तहिता मोहनदृष्टिश्चक्रहिता उज्ज्वलवाणी विक्रमदा वत्सलवाणी स्वान्तनदा मञ्जुलवाणी सम्मददा पन्नगवेणी साजयतु शारदराका चन्द्रमुखी तोयदमालाकारकचा मेचकपाधो जातदल श्रीहरचक्षुर्वासि कृपा चम्पकनासा गण्डविभा मण्डलखेलत्कुण्डलभा उक्तिषु वीणा बिम्बफल श्रीहरदन्तप्रावरणा निर्मलहासक्षालितदिग्भित्तिसमूहा मोहहरि काञ्चनमाला शोभिगला संततलीला बुद्धिकला विष्टपधारि क्षीरधर स्वर्णघट श्रीहारिकुचा कापि बिडौजो राज्यरमा
चेतसि माता भातु मम दिव्यसुधोर्मिर्भक्तिमतां पावकलीला पापकृतां व्योम्नि चरन्ति सक्रसखी शक्तिरमोघा मामवतु सम्मदयन्ति सर्वतनुं संशयमन्ति पापततिं सम्प्रधयन्ति सर्वमति संघटयन्ति प्राणबलं निर्जितशोका धूततमा संस्कृतचित्ता शुद्धतमा वासवशक्तिर्व्योमजुषः काचन वीचिर्मां विशतु उद्गतकीलं मूलमिदं भिन्नकपालं शीर्षमिदम् उद्गितमोहं चित्तमिदं वासवशक्तिर्मां विशतु दृश्यविरक्तं चक्षुरिदं भोगविरक्तं कायमिदं ध्येयविरक्ता बुद्धिरियं वासवशक्तिर्मां विशतु चक्षुरदृश्यज्वालभृता व्यापकखेन प्रोल्लसता विस्तृतकायं संदधति वासवशक्तिर्मां विशतु कायमजस्रं वज्रदृढं बुद्धिमशेषं व्याप्तिमती दिव्यतरङ्गैराधदति वासवशक्तिर्मां विशतु बुद्धिपतन्ति व्योमतलात् सन्ततमन्तः सर्वतनौ सम्प्रवहन्ति दिव्यझुरै वासवशक्तिर्मां विशतु भानुविभायां भासकता दिव्यसुधायां मोदकता कापि सुरायां मादकता वासवशक्तिर्मां विशतु भासयतान्मे सम्यग्रुतं मोदमुदारं पुष्यतु मे साधुमदं मे वर्धयता निर्जरभर्तुः शक्तिरजा कश्चन शक्तिं योगबलादात्मशरीरे वर्धयति येषु विवृद्धिं भक्तिमतः कस्यचिदीशे त्वं वपुषि साधयतां वा योगविदां कीर्तयतां वा भक्तिमतां वत्सलभावादिन्द्रवधूर्गर्भभुवां वा याति वशं यस्य समाधिः कोऽपि भवेदात्ममनीषा तस्य बलं यस्तव पादाम्भोजरतस्तस्य खलु त्वं देवि बलं द्वादशवर्षे योगबलाद्या खलु शक्तिर्युक्तमते तां च चिदातुं भक्तिमते कापि घटेते मातरलं योगबलाद्वा ध्यानकृतो भक्तिबलाद्वा कीर्तयतः यातु विवृद्धिं विश्वहिता वासवशक्तिर्मे वपुषि दुःखितमेतच्छ्रीरहितं भारतखण्डं सर्वहितं त्रातुमधीसा स्वर्जगत सूक्ष्मबुद्धिं मां कुरुतां सन्तु कवीनां भक्तुरिमे सुन्दरबन्धा शुद्धतमाः सन्मणिमध्या स्वर्जगतो राजमहिष्याः कन्नसुखाः इति मणिमध्यास्तबकम् मात्रासमकस्तबकम् शुक्लज्योतिप्रकरैर्व्याप्तः सूक्ष्मोऽप्यन्तान् हरितां भासः जिष्णोः पत्न्यां स्थिमिरारातिर्निःशेषं मे हरतान्मोहम् शृण्वत्कर्णा सदया लोका लोकेन्द्रस्य प्रियनारी सा नित्याक्रोशैर्विरुरुदध्वाणीं पायादेतां भरतक्षोणीम् देवेषु स्वपरिदीप्यन्ति भूतेष्विन्दौ परिखेलन्ति शक्तिर्जिष्णोर्द्विपदां सङ्घेहं तैतस्यां भुवि निद्राति निद्राणाया अपि ते ज्योतिर्गन्धादेते धरणी लोके मर्त्या किञ्चित् प्रभवन्ति से त्वं बुद्धा चेत् किमु वक्तव्यम् मेघच्छन्नोऽव्यरुणस्तेजो दद्यादेव प्रमदे जिष्णो अत्र स्थाना भवति ग्रन्थिच्छन्नाप्येवं कुरुते प्रज्ञाम् ध्यायामो यत्कथयामो यत्पश्यामो यच्छृणुयामो यच्छज्जीवामो वा तदिदं सर्वं निद्राणाया अपि ते भासा नाडीबन्धादभिमानाच्च छन्नामातर्भवति देहे एकापायादितरो नश्ये तस्माद्वेधा तपसः पन्था
चित्तं यस्य स्वजनिस्थाने प्रज्ञा बाह्या न भवेद्यस्य आधत्से त्वं भुवनाधीशे बुद्धा क्रीडां हृदये तस्य वाणी यस्य स्वजनिस्थाने दूरे कृत्वा मनसा सङ्गं मातस्तत्र प्रतिबुद्धात्वं श्लोकैर्लोकं कुरुषे बुद्धम् हित्वा दृश्यान् यदि सूक्ष्मायां चक्षुर्यस्य स्वमहो वृत्तौ विश्वालिप्ता जगतां मातर्जाग्रत्यस्मिन्नचला भासि शृण्वत्कर्णोदयिते जिष्णोरन्तः शब्दं ध्रियते यस्या बुद्धा भूत्वा विहता साधोरेके भावं कुरुषे तस्या यातायातं सततं पश्यद्य प्राणस्य प्रयतो मर्जः विश्वस्यष्टां तनुषे क्रीडां तस्मिन् बुद्धा तरुणीन्द्रस्य स्वान्तं यस्य प्रभवेत् कार्येष्वं वै तस्मिन् नयि निद्रासि आत्मा यस्य प्रभवेत् कार्येष्वं वै तस्मिन् नयि जागर्षि यस्याहन्ता भवति स्वान्ते तस्य स्वान्तं प्रभवेत् कर्तुं यस्याहन्ता भवति स्वात्मन्यात्मा तस्य प्रभवेत् कर्तुम् स्वान्तं यस्य प्रभवेत् कर्तुं तत्कर्माल्पं भवति व्यष्टे आत्मा यस्य प्रभवेत् कर्तुं तच्छाघ्यन्ते बलजित्कान्ते एतत् स्वान्तं हृदयाज्जातं शीर्षे वासं पृथगाधाय हार्दाहन्तां स्वयमाक्रम्य भ्रान्तानस्मान् कुरुते मातः अस्माकं भोः कुरुते बाधामस्मज्ज्योतिर्जननि प्राप्य स्वान्तेनैतत् कृतमन्यायं कान्ते जिष्णुः शृणुराग्नित्वम् स्वान्ते तेजो हृदयादाय चन्द्रे तेजो दिनभर्तुर्वा श्रान्तं यो मनते धीरस्तस्य स्वान्तं हृदि लीनं स्यात् मूलान्वेषि स्फुरदावृत्तं नीचैरायात् कबलीकृत्य जानन्त्येका हृदयस्थाने युञ्जानानां ज्वलसीसाने शीर्षे चन्द्रो हृदये भानुर्नेत्रे विद्युत्कुलकुण्डेऽग्निः सम्पद्यन्ते मघसोंसैस्ते जिष्णोः कान्ते सुतरांसस्ते मन्वानां त्वां शिरसि स्थाने पश्यन्तीं वा नयनस्थाने चेतन्तीं वा हृदयस्थाने राजन्तीं वा ज्वलनस्थाने यो नाध्यायेज्जगतां मातः कश्चित् श्रेया नवनौ नाथः पूतं वन्द्यं चरणं तस्य श्रेष्ठं वण्यं चरितं तस्य दोग्ध्रीं मायां रसनां वायो मन्त्रं मातर्जपति प्राज्ञः सोऽयं पात्रं करुणायास्ते सर्वं काम्यं लभते हस्ते छिन्नां भिन्नां सुतरां सन्नामन्नाभावादभितः खिन्नां एतां पातुं भरतक्षोणीं जाये जिष्णोः कुरु मां सक्तम् क्लुप्तैः सम्यक् बृहती छन्दस्यैतैर्मात्रा समकैर्वृत्तैः कर्णाध्वानं प्रविशद्भिः सा पौलोम्यं वा परितृप्तास्तु इति मात्रा समकस्तवकम् इति श्रीभगवन्महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोर्गणपते कृता इन्द्राणी सप्तशती चतुर्थं भार्गतं शतकं सम्पूर्णम्।